नमो आञ्जनेयं नमो दिव्यकायं नमो वायुपुत्रं नमो सूर्यमित्रं नमो निखिलरक्षाकरं रुद्ररूपं नमो मारुतिं रामदूतं नमामि नमो वानरेशं नमो दिव्यभासं नमो वज्रदेहं नमो ब्रह्मतेजम् नमो शत्रुसंहारकं वज्रकायं नमो मारुतिं रामदूतं नमामि नमो आञ्जनेयं नमो दिव्यकायं नमो वायुपुत्रं नमो सूर्यमित्रं नमो निखिलरक्षाकरं रुद्ररूपं नमो मारुतिं रामदूतं नमामि नमो वानरेशं नमो दिव्यभासं नमो वज्रदेहं नमो ब्रह्मतेजम् श्री हनुमत् प्रीत्यर्थं यथाशक्ति संभवित ओम काष्ठरकरा भवन्तश्चरकरा नागं शरकरत्वा वज्रो वैश्चरकराः पशरग्निं यश्चरकराभिरग्निं परमिनोति वज्रेणैवास्मै पशोन् परिगृह्णाति तस्मात् वज्रेण पशवः परिगृह्यस्मास्तेयान् सोनोपहरति त्रिसप्ताभिः पशुगामस्य यो मां पुष्पं वेदायाः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्योर्धोतविषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या देवी शिवतमा शिवं प्रभोवते तमे शिवाङ्गिरित्रतां गुरुमाहिवं सेः पुरुषं जगद शिवेन वचसा त्वागिरिशाश्चावधामसे यथा नः सर्वनिश्चगतयक्ष्मं सुमनान्यः असो यस्ताम्रो अरुणोदभद्रस्तु मङ्गलः ये चेमागं रुद्रवदे अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्चधन्वनस्त्वमुभयोराज्योर्यां प्राक्षुषे मुखाशिमोनस्तुमना भवान् विद्यन्तनः प्रबद्धिनो विशल्यो बाणवामुदा अनेशन्नस्येष व आधुरस्य निषङ्गलिः दाते हेतरमेष्टमहस्ते बभूवते तनु हरिभ्यस्तवो नमो नमः आतङ्वाणीभ्यः प्रतिदधानीभ्यश्च नमो नमः स्वपद्भ्यो जातेभ्योऽश्वपतिभ्यस्तवो नमः नम आव्यादिनेभ्यो नमः पर्णागितवर्णसिद्धाय नमोपगवाणागितोभिन्नते च नम आक्षिदते च प्रक्षिदते च नमो भक्तिरिकेभ्यो देवाभ्यं हृदयेभ्यो नमो विक्षिणकेभ्यो नमो विसंवद्येभ्यो असावीशानो भगवः पराशीनामुखाकृते सहस्राणि सहस्रशो रुद्राधिभूम्याम् तेषागुं सहस्रयोजने वशं दक्षिणादश प्रदीचेर्दशोदीचेर्दशोर्वास्तेभ्यो नमस्ते नो मृडयं दुदेयं विष्णो यच्च नो द्वेष्टि त्वं वोजं हे हिमाच मे वरिमाच मे प्रतिमाच मे वर्ष्णाच मे द्राघोयाच मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगश्च मे धनं च मे वसुश्च मे दिशिश्च मे क्रीडा च मे मोदश्च मे जातिश्च मे जनिष्यवानंद मे सोक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपदं च मार्थं च मार्गेण कल्पता आत्मा यज्ञेन कल्पता एका च मे त्रिस्तत मे पञ्चत मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे विश्वे देवा सोऽभवान् पृथिवीं सेर्मधुमनिष्येर् मधुजनिष्यपूर्वे साध्याः सन्ति देवाः अभ्यस्तम्भोरः पृथिव्यैरथाश्च विश्वकर्मणस्तमस्तदाधे तस्य त्वष्टा विदधद्रूपमेदे तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेतं पुरुषं महान्तम् पवनसुत हनुमान की पवनसुत हनुमान की
खादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षो शीर्ष्णोज्जोस्तमवर्तत पद्भ्यां भोमिर्दिशश्रोत्राद तथा लोकागुम्मकल्पयन् वेदाहमेतं पुरुषं महान्तो आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् मृत इह भवति नान्यः पन्थास्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे श्रीश्चिते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे शन्नो अस्त्वद्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ यस्ते मन्यो विदद्वज्रसायकसह गोजः पुष्यते विश्वमानुषभो साज्ञामदा समार्यन्त्वया युजा सहस्रतेन सह वासहस्रयज्ञे समितस्तप्तजिह्वा सप्तर्भयस्तप्तधामप्रियाणि होत्रा सप्तधात्वा इन्द्रसप्तयोनिराप्रणस्व घृतेन स्वाहा अग्नये सप्तहोत्राय नमाजा फलनीर्या भयास्वाय मे धर्ता च मे क्षेमच्च मे धुरिच्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञातं च मे सूर्च मे प्रभुश्च मे शीलं च मे लयश्च मातं च मे मृतं च मे यक्ष्मं च मे रामेश्च मे देवातश्च मे दीर्घायुष्मं च मे मित्रं च मे भयं च मे लं पृथिव्यात्मनेकं परिकल्पयामि आकाशवत्वात्मने पुष्पं परिकल्पयामि तेजस्तत्वात्मे दीपं दर्शयामि अमृतोपहारनैवेद्यं प्रोक्षापरिषिक्षा उल्लोद्भवस्वः प्रोक्षापरिषिक्षा उल्लोद्भवस्वः अमृतमस्तु अमृतोपस्मरणमते स्वाहा विघ्नेश्वराय नमः अमृतोपहारनैवेद्यां समर्पयामि ॐ भूस्वाहा भुवस्वाहा सुवस्वाहा गोत्वस्वाहा यज्ञेश्वराय नमः आच्यनैवेद्यां समर्पयामि ॐ लक्ष्मणसुत हनुमानि की यज्ञेश्वर भगवानि की राजा रामचंद्र प्रभु की स्वामी ओम पुष्पांजलिं समर्पयामि प्रदक्षिणो विश्वान् देवैनां विद्वान् योध्यस्मच्छुभदानमेनो भूयिष्णान् देवमुदेव विस्तेन आत्रिस्तेन महाकृतेन अपरिविरवस्तेन नमस्ते गाधवत्याय नमस्ते दक्षिणाग्नये नमः आहर महादेवे नमो महाकाण्डस्वयोपाध्याय कर्म ब्रह्मस्वरूपिणे स्वर्गावत्रज्ञेधानुरुद्धिहत्ववृन्दा माधवानन्दकेशवा कृष्णविष्णुदेवासुदेव नमोऽस्ते हस्तेन नमः नमस्ते गाधवत्याय नमस्ते दक्षिणाग्नये यज्ञेश्वराय महालक्ष्मी नमस्कारान् समर्पयामि अंदरू చెప్పండి స్వస్తి శ్రద్ధాం మేధాం యశః ప్రజ్ఞాం విద్యాం బుద్ధిం బలం ఆయుష్యం తేజః ఆరోగ్యం దేహి మే హవ్యవాహన श्रियं देहि मे हव्यवाहन श्रियं देहि मे हव्यवाहन ओम नमः जय हनुमान जय मुदय मुदय श्री हनुमान रामचंद्र रावण सबकु చేరదలచి విధ్వంసమును సృష్టించావు రావణ సభకు చేరదలచి విధ్వంసమును సృష్టించావు రావణ సైన్యపు రావము ఆపి భీతి భయములు కలిగించావు రామాయణమును నిలిపి అశోకవనమున చేరావు రామకార్యములను నిలిపి అశోకవనమున చేరావు దీనవదన రూపము చూసి సీతమ్మగ మనసున తెలిపి జయ జయ హనుమాన్ జయ హనుమాన్ జయ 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 శ్రీ హనుమాన్ రామచంద్ర జయ హనుమాన్ అభయప్రదాత జయ హనుమాన్ సంస్కృతగమైరిసే పంచమంతమీతము వెలిగే శోకాంతిని చూశావు జయ జయ హనుమాన్ జయ హనుమాన్ జయ జయ శ్రీ హనుమాన్